यूट्यूब ऐप पर घंटी बजाओ और खबरें अभी तक की हर खबर की अपडेट पाओ। अहम् गोविंद सिंह ईश्वर से शक्तम गृहामि यदहम् विधि द्वारा संस्थापितम् भारतस्य संविधानम् प्रति श्रद्धा एवं निष्ठा प्रतिष्ठामि। अहम् भारतस्य प्रभुताय तथा च अखंडताय मर्यादाम् रक्षिष्यामि। हिमाचल प्रदेश राज्यस्य मंत्री रूपेण स्वीय कर्तव्यानां श्रद्धापूर्वकम् एवं सिद्धान्तकरणे निर्वहणं करिष्यामि तथा च भयम् अथवा पक्षपातम् अनुरागम् अथवा द्वेषम् विना अहम् सर्वविधानां जनानां कृते संविधानानुसारे तथा च विधि अनुसारे न्यायं करिष्यामि। अहम् गोविंद सिंह ईश्वरस्य शपथं गृहामि यत् यः विषयः हिमाचल प्रदेश राज्यस्य मंत्री रूपेण मम विचारार्थ आगमिष्यति अथवा अहम् ज्ञास्यामि तदहम् कमपि जनम् अथवा जनान् पदवस्थाम् विहाय अहम् मंत्री रूपेण स्वीयानां कर्तव्यानां सम्यक् निर्वहणार्थम् अपेक्षितम् भवेत् अन्य अवस्थायाम् अहम् प्रत्यक्षेण रोक्ष रूपेण न सूचिष्यामि अथवा न प्रतिष्ठिष्यामि। धन्यवादः। धन्यवाद।